अभवत्? आगतं वा? अभवत्। सम्यक् अस्ति। हाँ, वीडियो कॉल् अस्ति। वीडियो कॉल् मम उपरि वा अस्मिन् उपरि? एकनिमिषम्। आम्, आगतम्? अस्तु, करोमि प्रारम्भम्। अस्तु। वसुदेवसुतं देवं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। सर्वेभ्यः संस्कृतमातुसमुपासकेभ्यः स्वकीय जीवनं समर्पितेभ्यः महापुरुषेभ्यः कृतसंकल्पकेभ्यः कार्यकर्तृभ्यः नमो नमः। जीवनं न शाश्वतं वैभवं न हि स्थिरं स्वार्थलेपनं विना यत्कृतं हि तच्चिरम् इति ध्येयं स्वीकृत्य कार्यं कुर्वाणो संस्कृतभारत्याः जयपुरप्रान्तस्य कार्यकर्तृभिः सञ्चाल्यमानायाम् अस्यां सत्कथा मन्दाकिनी इति कथाशृङ्खलायाम् अद्य कथाश्रावणाय अहं समुपस्थितोऽस्मि। आगतानां भवतां सर्वेषां भारतीपक्षतः अहं स्वागतं व्यवहरामि। अस्यां मन्दाकिन्यां वयं प्रतिदिनम् एकां नूतनां कथां श्रुत्वा अस्यां वयं निमज्जनं कुर्मः। अतः अद्यापि वयम् एकां नूतनां कथां श्रुत्वा अस्यां मन्दाकिन्यां निमज्जनं करिष्यामः। अद्यावधिः अस्मिन् कार्यक्रमे वयं कदाचित् महापुरुषसम्बन्धिनीं, कदाचित् शास्त्रसम्बन्धिनीं, कदाचित् च नीतिसम्बन्धिनीं कथां श्रुतवन्तः। एषा कथापि तासु कथासु एव अन्यतमा कथा अस्ति। अस्याः कथायाः शीर्षकः अस्ति अद्वितीयो योद्धा बर्बरिकः। मित्राणि, एनां कथां वयं शृणुमः। अस्माभिः महाभारतकालं चलनीयं भविष्यति। अतः आगच्छन्तु, चलामः वयं महाभारतकालम्। प्राचीनकाले यदा पाण्डवेभ्यः हस्तिनापुरप्रदेशस्य विभाजनं कृत्वा एकः निर्जनः प्रदेशः खाण्डवप्रस्थः प्रदत्तः, तदा पाण्डवाः तत्र गत्वा स्वकीयाम् एकां नूतनां राजधानीं स्थापितवन्तः। तस्याः राजधान्याः नाम आसीत् इन्द्रप्रस्थः। तस्याम् इन्द्रप्रस्थराजधान्यां
सर्वे पाण्डवाः सुखपूर्वकं जीवनं यापयन्तः आसन्। परं तदेव ईर्ष्यावशात् दुर्योधनः ताम् इन्द्रप्रस्थराजधानीमपि प्राप्तुम् इच्छति स्म। अतः सः तादृशयति यान् कृत्वा सः कथमपि इन्द्रप्रस्थराजधानीं प्राप्नुयात्। तन्निमित्तं सः धृतराष्ट्राज्ञया युधिष्ठिरं दूतक्रीडानिमित्तं हस्तिनापुरम् आह्वयति। तत्र हस्तिनापुरे दुर्योधनस्य मातुलः गान्धारनरेश शकुनिः दूतक्रीडायां पारङ्गतः आसीत्। सः दक्षः कुशलः आसीत् अस्यां क्रीडायाम्। अतः कपटव्यवहारेण सः युधिष्ठिरं पराजयति। अस्यां दूतक्रीडायां युधिष्ठिरः स्वकीयराज्यं स्वभ्रातॄन् स्वभार्यां च पराजितः। एवं प्रकारेण युधिष्ठिरस्य सर्वं नष्टं भवति। तदा युधिष्ठिराय 12 वर्षाणां वनवासकालः पुनश्च 1 वर्षस्य अज्ञातवासः। तदा युधिष्ठिरः स्वभ्रातृभिः स्वपत्न्याः सह च वनं गतवान्। 12 वनवासकालं वने यापितवान्। अनन्तरं 1 वर्षस्य अज्ञातवासः सः विराटनगरे यापयति। यदा तस्य अज्ञातवासः समाप्तं भवति तदा सः श्रीकृष्णेन पुनश्च विराटनरेशेन सह मन्त्रणां कृत्वा यत् इन्द्रप्रस्थराजधानी पुनः युधिष्ठिराय दद्यात् इति वार्तां मन्त्रं कृत्वा श्री शान्तिदूतरूपेण हस्तिनापुरं प्रेषयति। शान्तिदूतरूपेण हस्तिनापुरस्य राजसभां गच्छति। तत्र गत्वा धृतराष्ट्रं वदति, हे राजन्, पाण्डवाः 12 वर्षाणां वनवासकालम् उपभुज्य 1 वर्षस्य अज्ञातवासं ते पूर्णं कृतवन्तः। अतः अधुना भवता इन्द्रप्रस्थराजधानी पुनः तेभ्यः दद्यात्। तदा दुर्योधनः वदति, हे कृष्ण, अहं तेभ्यः पाण्डवेभ्यः किमपि न दास्यामि। तदा श्रीकृष्णः पुनः वदति, हे राजन्, पाण्डवाः 5 सन्ति। अतः तेभ्यः 5 पाण्डवेभ्यः 5 ग्रामान् एव यच्छन्तु। तदा दुर्योधनः वदति, हे कृष्णः, तेभ्यः पाण्डवेभ्यः अहम् एकां सूचीपरिमितां भूमिमपि न दास्यामि। एवं प्रकारेण महाभारतयुद्धस्य पृष्ठभूमिः निर्मितः भवति। अधुना महाभारतयुद्धः निश्चितः जातः। यदा युद्धः निश्चितः
तदा पाण्डवपक्षीयः योद्धः पाण्डवपक्षीयः कौरवपक्षीयः च सम्पूर्णभारतदेशात् राज्ञः आहूतवन्तः। तेषु आगतेषु राजसु केचन कौरवपक्षे केचन च पाण्डवपक्षे युद्धं कृतवन्तः। कौरवपक्षे पितामहः भीष्मः, गुरुद्रोणाचार्यः, कुलगुरुकृपाचार्यः, अंगराजकर्णः, मातुलः गान्धारनरेशः, शकुनिः, दुर्योधनः, पुनश्च दुर्योधनस्य भ्रातरः। मद्रनरेशः, विराटनरेशः, धृष्टद्युम्न, अभिमन्युः इत्यादयः योद्धारः युद्धार्थं युद्धभूमिं कुरुक्षेत्रम् आगच्छन्तः आसन्। अस्मिन् युद्धे श्रीकृष्णः भागम् ऊढवान्। यदा युद्धस्य विषये युद्धः निश्चितः अभवत् तदा दुर्योधनः श्रीकृष्णसमीपं गच्छति, वदति, हे कृष्णः, भवतापि युद्धं करणीयं, भवतापि मम पक्षे युद्धं करणीयं। तदा श्रीकृष्णः वदति, भो दुर्योधन, भवतः पुरतः विकल्पद्वयम्। एकस्मिन् पक्षे मम नारायणी सेना युद्धं करिष्यति, नारायणी सेना, चतस्रः अक्षोहिणी सेना, अपरस्मिन् एकाकी युद्धं करिष्यामि, तदपि निशस्त्र भूत्वा। तदा दुर्योधनः नारायणी सेनाम् अयाचत्। एवं प्रकारेण श्रीकृष्णः अपि पाण्डवपक्षे निशस्त्रं भूत्वा अस्मिन् युद्धे आसीत्। यदा उभयोः पक्षयोः मध्ये युद्धस्य सिद्धता प्रचलन्ती आसीत्, तदैव एकः वीरयोद्धा बर्बरिकः अपि अस्मिन् युद्धे भागं वोढुम् आगतः आसीत्, आगच्छन् आसीत्। बर्बरिकः कः, अस्मिन् विषये किञ्चित् वयं शृणुमः। पश्यन्तु, यदा लाक्षागृहात् पाण्डवाः बहिरागत्य एकस्मिन् वने गच्छन्तः आसन्, तदा तस्मिन् वने एका हिडिम्बा नामनी राक्षसी मिलिता। सा हिडिम्बा पाण्डुपुत्रेण भीमसेनेन सह विवाहं सम्पादितवती। तस्याः हिडिम्बायाः घटोत्कचस्य च पुत्रः भीमसेनस्य, क्षम्यतां, भीमसेनस्य च पुत्रः आसीत् अयं घटोत्कचः। अर्थात् हिडिम्बा भीमसेनयोः एकः जन्मम् अलभत्, तस्य नाम आसीत् घटोत्कचः। एकवारं प्राग् ज्योतिषपुराधीशः नरकासुरः शताधिक 16,000 कन्यानाम् अपहरणं कृतवान्। तदा देवः ताः कन्याः रक्षणे असमर्थः अभवन्। यदा ते रक्षाः करणे असमर्थः अभवन्, तदा देवराज इन्द्रः श्रीकृष्णसमीपं द्वारिकां गच्छति, वदति च, हे श्रीकृष्णः,
अधुना भवान् एव तु ताः कन्याः रक्षणे समर्थः अस्ति, अतः भवता ताः कन्या रक्षणीयः। तदा श्रीकृष्णः स्वकीयां सेनां स्वीकृत्य प्रागज्योतिषपुरं गच्छति। प्रागज्योतिषपुरस्य नारुः आसीत्, एका भगिनी आसीत्, नाम आसीत् नारवी। अतः नारुः तस्य हि नारव्यैः तासां कन्यानां रक्षाभारं यद् भवत्या एतासां कन्यानां रक्षा करणीया। परञ्च यदा सा ज्ञातवती यत् कृष्णः द्वारिकातः आगच्छति, तदा सा हि एकं स्थापितवती। यदा कृष्णः तत्र आगतः तदा सेना विद्युत्पाशेन असमर्था अभवत्। तदा श्रीकृष्णः घटोत्कचं स्मरति, घटोत्कचः तत्र आगच्छति। घटोत्कचः एकः महाकायः योद्धा आसीत्, अतः सः सहजरूपेण एव अन्तः प्रविशति। पूर्वं नारव्याः सह शास्त्रयुद्धम्, अनन्तरं च शस्त्रयुद्धं कृत्वा तां नारवीं पराजयति। तदा सा नारवी घटोत्कचेन सह श्रीकृष्णस्य आज्ञया अनुमत्या विवाहं सम्पादितवती। एतस्याः नारव्यः पुनश्च घटोत्कचस्य पुत्रः एव अयं बर्बरिकः आसीत्। बर्बरिकः पाण्डवशिबिरम् आगच्छति। यदा सः पाण्डवशिबिरम् आगच्छति तदा सर्वेपि पाण्डवाः तत्र आसन्। तदा पूर्वं सः स्वकीयं परिचयं प्रस्तौति, अनन्तरं अहमपि पाण्डवपक्षे एव युद्धं करिष्यामि। तदा सर्वेपि पाण्डवाः प्रसन्नाः भवन्ति। बर्बरिकः वदति, अहं पाण्डवपक्षे युद्धं करिष्यामि, परञ्च अथवा तस्मिन् एव पक्षे युद्धं करिष्यामि। तदा पाण्डवाः वदन्ति, किं भवान् युद्धमध्ये एव शत्रुपक्षं गमिष्यति? तदा बर्बरिकः वदति, आम्। तदा भीमसेनः वदति, पोते, किं यदि दुर्योधनस्य पराजयः भवति अथवा दुर्योधनस्य पराजयः भविष्यति, तदा किं भवान् तस्मिन् पक्षे युद्धं करिष्यति? तदा सः बर्बरिकः वदति, हे पितामह, यदि अन्ते दुर्योधनस्य पराजयः भविष्यति, सः दुःखं प्राप्स्यति, तदा अहं निश्चयेन तस्मिन् पक्षे एव युद्धं करिष्यामि। तदा पाण्डवाः चिन्तिताः अभवन्, दुःखिताः अभवन्। अपरस्मिन् पक्षे कौरवपक्षीया योद्धारः अपि एतद् ज्ञात्वा यत् बर्बरिकः पाण्डवपक्षे युद्धं करोति, तेपि चिन्तिताः। मित्राणि, उभयोः पक्षयोः योद्धारः चिन्तिताः आसन्। एतस्य कारणं किं? किमर्थम् एते योद्धारः चिन्तिताः आसन्? शृणुमः वयम्। एषः बर्बरिकः
बाल्यकालात् एव बलसम्पन्नः शक्तिसम्पन्नः आसीत्। मातुः कामाहिन्याः भक्तिम् अकरोत्। तदा माता कामाहिनी प्रसन्ना अभूत्। प्रसन्नां भूत्वा सा एतस्मै वीराय तिस्रः शक्तयः पराजित भवनस्य आशयः एषः अपराजेयः योद्धः आसीत्। एवं प्रकारेण सर्वे चिन्तिताः भवन्ति। तदा एव द्रौपदी श्रीकृष्णसमीपं गच्छति। श्रीकृष्णं वदति, हे कृष्ण, अस्याः समस्यायाः निवारणं भवान् एव कर्तुं शक्नोति। भवान् एव एकाकी एतादृशः अस्ति यः अस्याः समस्यायाः निवारणं करणे समर्थः अस्ति। तदा श्रीकृष्णः द्रौपदीं वदति, हे द्रौपदी, यदि शरीरस्य कश्चन अङ्गः शरीरं कष्टं पीडां ददाति चेत् सम्पूर्णं शरीरं न त्यक्तव्यं, केवलं सः। अतः तम अङ्गं वेषं धृत्वा बर्बरिकस्य पुरतः गच्छति। यदा श्रीकृष्णः तस्य पुरतः गच्छति तदा सः युद्धक्षेत्रं कुरुक्षेत्रं गच्छन् आसीत्। श्रीकृष्णः ब्राह्मणवेषे तस्य पुरतः गत्वा वदति, भो बर्बरिक, भवान् कुत्र गच्छन् अस्ति? तदा बर्बरिकः वदति, हे ब्राह्मणश्रेष्ठ, अहं युद्धक्षेत्रं कुरुक्षेत्रं गच्छन् अस्मि। तदा श्रीकृष्णः वदति, अयि भो, बलशालिनः गच्छन्ति, भवान् तु बालकः अस्ति, किं करिष्यति तत्र? सः बर्बरिकः वदति, हे ब्राह्मण, मम समीपे मातुः कामाख्यायाः तिस्रः यः पुनश्च अपराजितभवनस्य आशीषः प्राप्तः अस्मि अहम्। तदा श्रीकृष्णः वदति, तत्र युद्धक्षेत्रे कुरुक्षेत्रे तु 18 अक्षौहिणी सेनाः सन्ति, योद्धारः सन्ति। 18 अक्षौहिणी सेना अर्थात प्रायः 6.5 अर्बुद परिमितः सेनाः, एतावत्यः सेनाः युद्धे सन्ति। तत्र भवान् किं करिष्यति? तदा सः बर्बरिकः वदति, हे विप्रवर, अहम् एकेन एव बाणेन युद्धभूमौ समुपस्थितः सर्वाः सेनाः सर्वान् च एकस्मिन् बाणे एकेन एव बाणेन नष्टुं कर्तुं समर्थो अस्मि। तदा श्रीकृष्णः वदति, एवं तु भविष्यति, अक्षौहिणी सेना एकेन। तदा बर्बरिकः वदति, हे ब्राह्मण श्रेष्ठः, भवान् पुरतः एकः अश्वत्थवृक्षः पश्यन् अस्ति। अहम् अस्य अश्वत्थवृक्षस्य सर्वाणि पत्राणि एकेन एव बाणेन छिद्रितानि कर्तुं शक्नोमि। तदा श्रीकृष्णः वदति, दर्शयतु। तदा बर्बरिकः
बाणं सन्धाय मातु कामाख्याः देव्याः स्मरणं करोति, तदेव श्रीकृष्णः तस्य अश्वत्थवृक्षस्य समीपं गत्वा एकं पत्रं पादमधः स्थापयति। यदा बर्बरिकः बाणं चालयति, वृक्षस्य सर्वाणि पत्राणि छिद्रितानि भवन्ति, पुनश्च तत् पत्रम् अपि छिद्रितं भवति यत् श्रीकृष्णस्य पादमधः आसीत्। तदा श्रीकृष्णः बर्बरिकं पृच्छति, भो बर्बरिक, भवान् कस्मिन् पक्षे युद्धं करिष्यति? तदा श्रीकृष्णः वदति, तदा बर्बरिकः वदति, भो विप्रवर, अहं प्रारम्भे तु कौरवपक्षे युद्धं क्षम्यतां पाण्डवपक्षे युद्धं करिष्यामि, परम् अन्तिमपक्षस्य पराजयः भविष्यति अथवा यः पक्षः दुर्बलतां प्राप्स्यति तस्मिन् एव पक्षे अहं वदति। किं यदि दुर्बलतां प्राप्स्यति, दुर्योधनस्य पराजयः भविष्यति, तदा किं भवान् तस्मिन् पक्षे युद्धं करिष्यति? तदा बर्बरिकः वदति, अहं निश्चयेन तस्मिन्नेव पक्षे युद्धं करिष्यामि। तदा वदति, भवता पाण्डवपक्षे युद्धं करणीयम्। दुर्योधनः असत्यमार्गं, अधर्मपथं, अकर्तव्यपथं चलन्, अतः भवता पाण्डवपक्षे युद्धं करणीयं, न तु दुर्योधनपक्षे। हे विप्रवर, कः धर्मः कः अधर्मः, किं सत्यं किम् असत्यं, किं अहं तु केवलं यां प्रतिज्ञाम् अहं कृतवान् सर्वदापि पराजित। तदा श्रीकृष्णः स्वकीय चतुर्भुज रूपे तस्य समक्षम् आगच्छति। यदा सः बर्बरिकः श्रीकृष्णं प्रणमति च, तदा श्रीकृष्णः अहं किञ्चित् याचे, किं भवान् दास्यति? कः वदति, हे प्रभो, एतत्तु मम सौभाग्यं यत् भवान् याचते। तदा श्रीकृष्णः विराट स्व न हाम् आगतम् एकः स्वकीय शिरं स्वखड्गेन श्रीकृष्णाय समर्पयति। तदा श्रीकृष्णः तं बर्बरिकं वदति, भो बर्बरिकः, भवान् अद्य आरभ्य आगतवान् आसन्, युद्धभूमिम् आगतवान् आसन्, परम् अधुना युद्धे भागं वोढुं तु समर्थः नास्मि। अतः तदा बर्बरिकः वदति, अहम् एनं सम्पूर्णं युद्धं द्रष्टुम् इच्छामि। अतः तस्य बर्बरिकस्य इच्छां ज्ञात्वा श्रीकृष्णः तस्य शिरः एकस्मिन् उच्चस्थाने स्थापयति। सः सर्वं युद्धं पश्यति। यदा युद्धः समाप्तः भवति
पाण्डवानां विजयः भवति तदा पाण्डवाः मन्त्रणां कुर्वन्तः आसन् यत् अस्मिन् युद्धे कस्य महद् योगदानम् आसीत्। केचन वदन्ति भीमसेनस्य, केचन वदन्ति अर्जुनस्य। तदा श्रीकृष्णः वदति एतस्य सम्पूर्णयुद्धस्य द्रष्टा बर्बरिकः अस्ति। अस्मिन् विषये सः एव प्रष्टव्यः। अतः सर्वेपि मिलित्वा सर्वे पाण्डवाः कृष्णेन सह तत्र गच्छति यत्र बर्बरिकः आसीत्। तत्र गत्वा पाण्डवाः वदन्ति अस्मिन् युद्धे कस्य महद् योगदानम् आसीत्। तदा बर्बरिकः वदति अत्र पाण्डवानां तु योगदानम्, अतः एषः तु प्रश्नः एव नास्ति यत् पाण्डवेषु कस्य योगदानं महदासीत्। मया तु सम्पूर्णयुद्धभूमौ केवलं श्रीकृष्णस्य सुदर्शनचक्रमेव दृष्टम्। अतः श्रीकृष्णस्य एव सम्पूर्ण तस्यैव योगदानं सर्वाधिकम् आसीत्। एवं प्रकारेण सः वीरः बर्बरिकः पाण्डवानाम् अहङ्कारं त्रोटितवान्। सः एव वीरः बर्बरिकः अद्यावधि राजस्थानप्रान्तस्य सीकर जिल्लायां सीकर जनपदे खाटूश्याम नामकस्थाने विराजते। श्यामबाबा इति नाम्ना वयं जानीमः। यः वीरः स्वप्रतिज्ञावशात् स्वकीय शिरः अपि श्रीकृष्णाय समर्पितवान्। अन्ते कृष्णः तस्मै वीराय बर्बरिकाय आशिषं प्रददाति। बर्बरिक, भवान् कलियुगे जनानां जीवनकष्टैः पराजितानां च सहायकारणात् पूजितः भविष्यति। तादृशस्य वचनपालकस्य, प्रतिज्ञापालकस्य, जनानां सहायकारकस्य अस्य वीरस्य बर्बरिकस्य इयं कथा आसीत्। इयं कथा भवद्भ्यः सर्वेभ्यः